भगवत्यार्यतारादेव्या नमस्कारैकविंशतिस्तोत्रं नमस्तारे तुरे वीरे क्षणद्युतिनिभेक्षणे त्रैलोक्यनाथवक्त्राब्ज विकसत्केसरोद्भवे नमः शतशरच्चन्द्रसम्पूर्णपटलानने तारे सहस्रनिकरा प्रहसत्किरणोज्ज्वले नमः कनकनीलाब्ज पाणिपद्मविभूषिते दानवीर्यतपाक्षान्ति तितीक्षाध्यानगोचरे नमस्तथागतोष्णीश विजयानन्तचारिणि अशेषपारमिप्राप्त जिनपुत्रनिषेविते नमस्तुत्तरओंकार पूरिताशादिगन्तरे सप्तलोकक्रमाक्रान्ति निशेषाकर्षणक्षमे नमः शक्रानलब्रह्म मरुद्विश्वेश्वरार्चिते भूतवेतालगन्धर्वगणयक्ष पुरस्कृते नमस्त्रडिति फट्कार परयन्त्रप्रमर्दिनी प्रत्यालीढपदन्यासे शिखिज्वालाकुलोज्ज्वले नमस्तुरे महाघोरे मारवीरविनाशिनि भ्रिकुटीकृतवक्त्राब्ज सर्वशत्रुनिषूदिनि नमस्त्रिरत्नमुद्राङ्क हृद्याङ्गुलिविभूषिते भूषिताशेषदिक्चक्र निकरस्वकराकुले नमः प्रमुदितोद्दीप्तमुकुटाक्षिप्तमालिनि हसत्प्रहसतुत्तारे मारलोकवशां करी नमः समन्तभूपाल पटलाकर्षणक्षमे चलद्भ्रुकुटिहूङ्कार सर्वापत्तिविमोचिनि नमः शिखण्डखण्डेन्दु मुकुटाभरणोज्ज्वले अमिताभा जटाभार भास्वरकिरणे ध्रुवे नमः कल्पान्त उदभुक् ज्वालामालान्तरस्थिते आलीढमुदिताबद्ध रिपुचक्रविनाशिनि नमः करतलाघाताचरणाहतभूतले भ्रिकुटीकृतहूङ्कार सप्तपातालभेदिनि नमः शिवे शुभे शान्ते शान्तनिर्वाणगोचरे स्वाहा प्रणवसंयुक्ते महापातकनाशिनि नमः प्रमुदिताबद्ध रिपुगात्रप्रभेदिनि दशाक्षरपदन्यासे विद्या ओङ्कारदीपिते नमस्तुरे पदाघाता ओङ्काराकारबीजिते मेरुमन्द्रविन्ध्यैश्च भुवनत्रयचालिनि नमः सुरे सराकार हरिणाङ्ककरस्थिते तारद्विरुक्तफट्कारैरशेषविषनाशिनि नमः सुरगणाध्यक्षे सुरकिन्नरसेविते आबद्धमुदिताभोग कलिदुःस्वप्ननाशिनि नमश्चन्द्रार्कसम्पूर्ण नयनाद्युतिभास्वरे हरद्विरुक्तदुत्तारैर्विषमज्वरनाशिनि नमस्त्रितत्त्वविन्यासे शिवशक्तिसमन्विते ग्रहवेतालयक्षोभा नाशिनी प्रवरे तुरे मन्त्रमूलमिदं स्तोत्रं नमस्कारैकविंशकं यः पठेत् प्रयतो धीमान् देव्या भक्तिः समन्वितः सायं वा प्रातरुत्थाय स्मरेत् सर्वभयप्रदं सर्वपापप्रशमनं सर्वदुर्गतिनाशनम् अभिषिक्तो भवेत्तूर्णं सप्तभिर्जिनकोटिभिः अस्मिन् महत्त्वमासाद्य सोऽन्ते बुद्धपदं व्रजेत्। विषं तस्य महाघोरं स्थावरं वाथ जङ्गमं स्मरणात् प्रलयं याति खादितं पीतमेव वा ग्रहज्वरविषार्तानां परमार्तिविनाशनम् अन्येषां चैव सत्त्वानां। द्वित्रिसप्ताभिवर्तनात्। पुत्रकामो लभेत् पुत्रं धनकामो लभेत् धनं सर्वकामानवाप्नोति न विघ्नैः प्रतिहन्यते। इति श्री सम्यक् सम्बुद्ध वैरोचनाभिभाषितं भगवत्यार्यताराया देव्या नमस्कारैकविंशतिस्तोत्रं गुणानुशंसासहितं सम्पूर्णं समाप्तं। शुभम्।